ऐं ह्रीं श्रीं अवधुद्धरणाय ह्रां ह्रीं रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं श्री श्रुतंगत्तसं युवानं मृगन्नभयोपात्रमुग्रं प्रौढाचरित्रे रुद्धस्तवानो अन्यन्ते अस्मिन्नोपन्तु सेनाः। श्रीं सौद्दुं ओं नमो भगवति हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणि हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं ह्रीं श्रीं आवधुद्धरणाय ह्रां ह्रीं रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं परिणोरुद्धस्य हेतुरुणक्तु परित्वेषस्य दुर्मदर्गायोः अवश्चरामयोद्वश्वनुष्वमेध्वत्तोकाय तनयाय मुडया। श्रीं सौद्दुं ओं नमो भगवति हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणि हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं श्रीं अवधुद्धरणाय ह्रां ह्रीं रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं मीडुष्टमस्योतमस्यो न समना भव परमेव क्षायुधं निधाय कृत्युं वसानम् आचर्बिना कम्बिभृदागहि। श्रीं सौद्दुं ओं नमो भगवति हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणि हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं श्रीं अवधुद्धरणाय ह्रां ह्रीं रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं विगर्जविलोहित नमस्ते अस्तु भगवन् यास्ते सहस्रं हेतयोन्यमस्मिन्नोपन्तु तामः। श्रीं सौद्दुं ओं नमो भगवति हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणि हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं श्रीं अवधुद्धरणाय ह्रां ह्रीं रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं सहस्राणि सहस्रदा बाहुस्तव हेतयः तासामीशानो भगवत्पराचीन मुखाकृति। श्रीं सौद्दुं ओं नमो भगवति हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणि हिरण्यं समृद्धिं देहि मे स्वाहा।